श्री शिर्डी साई अष्टोत्तरशतनामावली। ॐ श्री साईनाथाय नमः। ॐ लक्ष्मीनारायणाय नमः। ॐ कृष्णरामशिवमारुत्यादिरूपाय नमः। ॐ शेषसायिने नमः। ॐ गोदावरीतटशिर्डिवासिने नमः। ॐ भक्तहृदयाय नमः। ॐ सर्वहृद्यापिने नमः। ॐ भूतावासाय नमः। ॐ भूतभविष्यद्भाववर्जिताय नमः। ॐ कालातीताय नमः। ॐ कालाय नमः। ॐ कालकालाय नमः। ॐ कालदर्पदमनाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ अमर्त्याय नमः। ॐ मर्त्याभवप्रदाय नमः। ॐ जीवाधाराय नमः। ॐ सर्वाधाराय नमः। ॐ भक्तवसनसमर्थाय नमः। ॐ भक्तावनप्रतिज्ञासमर्थाय नमः। ॐ अन्नवस्त्रदायाय नमः। ॐ आरोग्यक्षेमदायाय नमः। ॐ धनमाङ्गल्यप्रदायाय नमः। ॐ बुद्धिसिद्धिप्रदायाय नमः। ॐ पुत्रमित्रकळत्रबन्धुदयाय नमः। ॐ योगक्षेमवहायाय नमः। ॐ आपद्बान्धवाय नमः। ॐ मार्गबन्धवे नमः। ॐ भुक्तिमुक्तिस्वर्गापदाय नमः। ॐ प्रियाय नमः। ॐ प्रीतिवर्धनाय नमः। ॐ अन्तर्यामिने नमः। ॐ सच्चिदात्मने नमः। ॐ नित्यानन्दाय नमः। ॐ परमसुखाय नमः। ॐ परमेश्वराय नमः। ॐ परब्रह्मणे नमः। ॐ परमात्मने नमः। ॐ ज्ञानस्वरूपिणे नमः। ॐ जगत्प्रते नमः। ॐ भक्तानां मातृपितृपितामहाय नमः। ॐ भक्ताभवप्रदाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तानुग्रहकान्ताय नमः। ॐ शरणागतवत्सलाय नमः। ॐ भक्तिशक्तिप्रदाय नमः। ॐ ज्ञानवैराग्यदायाय नमः। ॐ प्रेमप्रदाय नमः। ॐ संसारदौर्बल्यपापकर्मक्षयकराय नमः। हृदयग्रन्थिभेदकाय नमः। ॐ कर्मध्वंसिन्ये नमः। ॐ शुद्धसत्यशिस्ताय नमः। ॐ गुणातीतगुणात्मने नमः। ॐ अनन्तकल्याणगुणाय नमः। ॐ अमितपराक्रमाय नमः। ॐ जयने नमः। ॐ दुर्दर्शाक्षोभ्याय नमः। ॐ अपराजिताय नमः। ॐ त्रिलोकेशाधिपतये नमः। ॐ असत्यरहिताय नमः। ॐ सर्वशक्तिमूर्तये नमः। ॐ सुलोचनाय नमः। ॐ बहुरूपविश्वरूपमूर्तये नमः। ॐ अरूपव्यक्ताय नमः। ॐ अचिन्त्याय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वान्तर्यामिने नमः। ॐ मनोवागतीताय नमः। ॐ प्रेममूर्तये नमः। ॐ सुलभदुर्लभाय नमः। ॐ असहायसहायाय नमः। ॐ अनाथनाथ दीनबन्धवे नमः। ॐ सर्वभारभृते नमः। ॐ अकर्माणे कर्मसुकर्मणे नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ तीर्थाय नमः। ॐ वासुदेवाय नमः। ॐ सताङ्गतये नमः। ॐ सत्परायणाय नमः। ॐ लोकनाथाय नमः। ॐ पावनानघाय नमः। ॐ अमृतांसवे नमः। ॐ भास्करप्रभाय नमः। ॐ ब्रह्मचर्यतश्चर्यादि सुव्रताय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ सिद्धेश्वराय नमः। ॐ सिद्धिसङ्कल्पाय नमः। ॐ योगीश्वराय नमः। ॐ भगवते नमः। ॐ भक्तवस्याय नमः। ॐ सत्पुरुषाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सत्यतत्त्वबोधकाय नमः। कामादिसर्वज्ञानध्वंसिन्ये नमः। ॐ अभेदानन्दशुभप्रदाय नमः। ॐ समसर्वमतसम्मताय नमः। ॐ दक्षिणामूर्तये नमः। ॐ श्रीवेङ्कटेशरमणाय नमः। ॐ अद्भुतानन्दचर्याय नमः। ॐ प्रसन्नार्तिहराय नमः। ॐ संसारसर्वदुःखक्षयकराय नमः। सर्ववित्सर्वतोमुखाय नमः। ॐ सर्वान्तर्बहिस्थिताय नमः। ॐ सर्वमङ्गलकराय नमः। ॐ सर्वाभीष्टप्रदाय नमः। ॐ समरसन्मार्गस्थापनाय नमः। ॐ समस्तसद्गुरुसायिनाथाय नमः। इति श्री शिर्डी साई अष्टोत्तरशतनामावली सम्पूर्णम्।